रानो न ओरो रुलो रानः आनो न आनो देव देव न आनो देव नो देव देव नो देव ऋषो ऋषो देव नो देव ऋषः देव ऋषो ऋषो देव देव ऋषस्पाहि पाहि ऋषो देव देव ऋषस्पाहि ऋषस्पाहि पाहि ऋषो ऋषस्पाहि सुमित्राः सुमित्राः पाहि ऋषो ऋषस्पाहि सुमित्राः पाहि सुमित्राः सुमित्राः पाहि पाहि सुमित्राणो न सुमित्राः पाहि पाहि सुमित्राणः सुमित्रानो न सुमित्राः सुमित्रान् आपो न सुमित्राः सुमित्रान् सुमित्रा इति सुमित्राः आपो नो न आपवोषधज ओषधज आपो नो न आपवोषधजः आप ओषधय ओषधय आप ओषधयः सन्तु सन्तोषधय आप ओषधयः सन्तु ओषधयः सन्तु सन्तोषधज ओषधयः सन्तु दुर्मित्राः सन्तोषधज ओषधयः सन्तु दुर्मित्राः दुर्मित्राः सन्तु सन्तु दुर्मित्रास्तस्मै तस्मै दुर्मित्राः सन्तु सन्तु दुर्मित्रास्तस्मै दुर्मित्रास्तस्मै तस्मै दुर्मित्रास्तस्मै भोजासुर्भोजासुस्तस्मै दुर्मित्रास्तस्मै भोजासुः दुर्मित्रा इति दुः मित्राः तस्मै भोजासुर्भोजासुस्तस्मै तस्मै भोजासुर्यो यो भोजासुस्तस्मै तस्मै भोजासुर्यः भोजासुर्यो भोजासुर्भोजासुर्यो अस्मानस्मानयो भोजासुर्भोजासुर्यो अस्मान अस्मान् यो अस्मान् द्वेष्टि द्वेष्ट्यस्मान् यो अस्मान् द्वेष्टि अस्मान् द्वेष्टि द्वेष्ट्यस्मानस्मान् द्वेष्ट्ययं द्वेष्ट्यस्मानस्मान् द्वेष्ट्ययं द्वेष्ट्ययं द्वेष्टि द्वेष्ट्यं च जयं द्वेष्टि द्वेष्ट्यं च यं च वयं वयं च यं च वयं च वयं वगं च वगं विष्मो वगं च वगं विष्मः विष्मो वयं वयं विष्मो देवीर्देवीर्विष्मो वयं वयं विष्मो देवीः विष्मो देवीर्विष्मो देवीरापो देवीर्विष्मो देवीरापः देवीरापो देवीर्देवीराप एष एष आपो देवीर्देवीराप एषः आप एष आप एष वोव एष आप एष वः एष वोव एष वो गर्भो गर्भोव एष वो गर्भः गर्भो वो गर्भस्तन्तं गर्भो वो गर्भस्तं गर्भस्तन्तं गर्भो गर्भस्तं वो वस्तं गर्भो गर्भस्तं वः वो वस्तन्तं वस्सुप्रीतकं सुप्रीतं वस्तन्तं वस्सुप्रीतं वस्सुप्रीतकं सुप्रीतं वो वस्सुप्रीतकं सुभृतकं सुभृतकं सुप्रीतं वो वस्सुप्रीतकं सुभृतं सुप्रीतकं सुभृतकं सुप्रीतकं सुभृतम कर्म सुभृतकं सुप्रीतकं सुभृतम कर्म सुप्रीतमिति सुप्रीतं सुभृतम कर्म सुभृतम कर्म देवेषु देवेश कर्म सुभृतम कर्म देवेषु सुभृतमिति सुभृतं कर्म देवेषु देवेश्व कर्म देवेषु नो देवेश्व कर्म देवेषु नः देवेषु नो देवेषु नः सुकृतो नो देवेषु नः सुकृतः सुकृतो नो नः सुकृतो ब्रूतात् सुकृतो नो नः सुकृतो ब्रूतात् सुकृतो ब्रूतात् प्रतिगितो ब्रूतात् सुकृतो ब्रूतात् प्रतिगितः सुकृत इति सुकृतः प्रतिगितो ब्रूतात् प्रतिगितो वरुणस्य प्रतिगितो ब्रूतात् प्रतिगितो वरुणस्य प्रतिगितो वरुणस्य पाशो वरुणस्य प्रतिगितो वरुणस्य पाशः प्रतियुत इति प्रतियुतः वरुणस्य पाशो वरुणस्य पाशः प्रत्यस्तः पाशो वरुणस्य पाशः प्रत्यस्तः प्रत्यस्तः पाशः प्रत्यस्तो वरुणस्य प्रत्यस्तः पाशः प्रत्यस्तो वरुणस्य प्रत्यस्तो वरुणस्य पाशः पाशो वरुणस्य प्रत्यस्तो वरुणस्य
पाशः प्रत्यस्तगिति प्रति अस्तः वरुणस्य पाशः पाशो वरुणस्य पाश एध एधः पाशो वरुणस्य पाश एधः पाशगेधगेधः पाशः पाशगेधोऽस्यस्येधः पाशः पाशगेधोऽसि एधोऽस्यस्येध एधोऽस्येधिषि मह्येधिषि मह्यस्येध एधोऽस्येधिषि महि अस्येधिषि मह्येधिषि मह्यस्यस्येधिषि महि समित् समिदेधिषि मह्यस्यस्येधिषि महि समित् एधिषि महि समित् समिदेधिषि मह्येधिषि महि समिदस्यधि समिदेधिषि मह्येधिषि महि समिदसि समिदस्यधि समित् समिदसि तेजस्तेजोसि समित् समिदसि तेजः समिदिति साम्यित् तेजस्तेजो अस्य सितेजो अस्य सितेजो अस्य सितेजोसि तेजोऽस्य तेजस्तेजोऽसि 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 तेजः सितेजस्तेजो अस्य सितेजो मयि मयि तेजो अस्य सितेजो मयि तेजो मयि मयि तेजस्तेजो मयि धेहि धेहि मयि तेजस्तेजो मयि धेहि मयि धेहि धेहि मयि मयि धेह्यपोपो धेहि मयि मयि धेह्यपः धेह्यपो धेहि धेह्यपो अन्मन् वपो धेहि धेह्यपो अनो अपो अन्वन् वपोपो अन्वचारिषमचारिषमन् वपोपो अन्वचारिषम् अन्वचारिषमचारिषमन्वन्वचारिषकं रसेन रसेनाचारिषमन्वन्वचारिषकं रसेन चारिषगो रसेन रसेनाचारिषमचारिषगो रसेन सगुं सगुं रसेनाचारिषमचारिषगो रसेन सं रसेन सगं रसेन समसृक्ष्मह्यसृक्ष्महि सगं रसेन समसृक्ष्महि समसृक्ष्मह्य सृक्ष्महि सगुं समसृक्ष्महि असृक्ष्महीत्यसृक्ष्महि पयस्वागुम् अग्ने पयस्वान् पयस्वागुम् अग्न आग्ने पयस्वान् पयस्वागुम् अग्न आग्ने आगममगममाग्ने आगमम् आगममगममागमन्तन्तमगममागमन्तम् अगमन्तन्तमगममगमन्तं मामातमगममगमन्तं मातन्तम् मासगुं सम्मातन्तम् मासम् मासकं सम्मासकं सृज सृज सम्मासकं सृज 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 सगुं सगुं सृज वर्चसा वर्चसा सृज सगुं सगुं सृज वर्चसा सृज वर्चसा वर्चसा सृज सृज वर्चसा वर्चसेति वर्चसा त्वायोजस्त्वा हृदा हृदा त्वायोजस्त्वा हृदा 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 कीरिणा कीरिणा हृदा हृदा कीरिणा हृदा कीरिणा कीरिणा हृदा हृदा कीरिणा मन्यमानो मन्यमानः कीरिणा हृदा हृदा कीरिणा मन्यमानः मन्यमानो मन्यमानः कीरिणा कीरिणा मन्यमानो मर्त्यममर्त्यं मन्यमानः कीरिणा कीरिणा मन्यमानो मर्त्यम् मन्यमानो मर्त्यममर्त्यं मन्यमानो मन्यमानो मर्त्यं मर्त्यो मर्त्यो अमर्त्यं मन्यमानो मर्त्यं मर्त्यः अमर्त्यं मर्त्यो मर्त्यो अमर्त्यममर्त्यं मर्त्यो जोहवीमि मर्त्यो अमर्त्यममर्त्यं मर्त्यो जोहवीमि मर्त्यो जोहवीमि मर्त्यो जोहवीमि जोहवीमि जातवेदो यशो जातवेदो यशो अस्मास्मस्मास यशो जातवेदो यशो अस्मासु जातवेदगिति जातवेदः यशो अस्मास्मस्मास यशो अस्मासु धेहि धेह्यस्मासु यशो अस्मासु धेहि अस्मासु धेहि धेह्यस्मास्वस्मासु धेहि प्रजाभिर्ध्यस्मास्वस्मासु धेहि प्रजाभिः धेहि प्रदाभिर्धेहि धेहि प्रदाभिरग्ने अग्ने प्रदाभिर्धेहि धेहि प्रदाभिरग्ने अग्ने प्रजाभिरग्ने अमृतत्वमग्ने प्रजाभिरग्ने अमृतत्वम् प्रदाभिरिति प्राजाभिः अमृतत्वमग्ने अग्ने अमृतत्वमश्यामश्यामृतत्वमग्ने अग्ने अमृतत्वमश्याम अमृतत्वमश्यामृतत्वमश्यामृतत्वमित्यमृतत्वम् अस्यामित्यस्याम् यस्मै त्वगुं सुकृते त्वय्यस्मै त्वगुं सुकृते सुकृते त्वं त्वगुं सुकृते जातवेदः सुकृते त्वं
सुकृतगं सुकृते जातवेदः सुकृते जातवेदो जातवेदः सुकृते सुकृते जातवेद उपजातवेदः सुकृते सुकृते जातवेद सुकृतगिति सुकृते जातवेद उपजातवेदो जातवेद उलोकं लोकमुजातवेदो जातवेद उलोकं जातवेद इति जातवेदः उलोकं लोकमुलोकमग्ने अग्ने लोकमुलोकमग्ने लोकमग्ने अग्ने लोकं लोकमग्ने कृणवः कृणवो अग्ने लोकं लोकमग्ने कृणवः अग्ने कृणवः कृणवो अग्ने अग्ने कृणवस्योनग्गस्योनं कृणवो अग्ने अग्ने कृणवस्योनं कृणवस्योनग्गस्योनं कृणवः कृणवस्योनं स्योनमिति स्योनम् अश्विनकुंससो अश्विनमश्विनकुंसपुत्रिणं पुत्रिणकुंसो अश्विनमश्विनकुंसपुत्रिणं सपुत्रिणं पुत्रिणकुं सपुत्रिणं वीरवन्तं वीरवन्तं पुत्रिणकुं सपुत्रिणं वीरवन्तं पुत्रिणं वीरवन्तं वीरवन्तं पुत्रिणं पुत्रिणं वीरवन्तं गोमन्तं गोमन्तं वीरवन्तं पुत्रिणं पुत्रिणं वीरवन्तं गोमन्तं वीरवन्तं गोमन्तं गोमन्तं वीरवन्तं वीरवन्तं गोमन्तकं रयिगं रयिं गोमन्तं वीरवन्तं वीरवन्तं गोमन्तकं रयिं वीरवन्तमिति वीरवन्तं गोमन्तकं रयिगं रयिं गोमन्तं गोमन्तकं रयिन्नशते नशते रयिं गोमन्तं गोमन्तकं रयिन्नशते गोमन्तमिति गोमन्तं रयिन्नशते नशते रयिगुं रयिन्नशते स्वस्ति स्वस्ति नशते रयिगुं रयिन्नशते स्वस्ति नशते स्वस्ति स्वस्ति नशते नशते स्वस्ति स्वस्तीति स्वस्ति त्वे सुपुत्र पुत्र सुत्वे त्वे सुपुत्र त्वे इति त्वे सुपुत्र पुत्र सुपुत्र शवसः शवसः पुत्र सुपुत्र शवसः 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 पुत्र पुत्र शवसो वृत्रन्न वृत्रं शवसः पुत्र पुत्र शवसो वृत्रन् शवसो वृत्रन्न वृत्रं शवसः शवसो वृत्रं कामकातयः कामकातयो वृत्रं शवसः शवसो वृत्रं कामकातयः वृत्रं कामकातयः कामकातयो वृत्रन्न वृत्रं कामकातयः कामकातय इति कामकातयः त्वां त्वान्नन त्वामिन्द्रेन्द्र त्वान्नन त्वामिन्द्र त्वामिन्द्रेन्द्र त्वां त्वामिन्द्रात्यतीन्द्र त्वां त्वामिन्द्राति इन्द्रात्यति इन्द्रेन्द्रातिरिच्यते रिच्यते अति इन्द्रेन्द्रातिरिच्यते रिच्यते रिच्यते अत्यतिरिच्यते रिच्यत इति रिच्यते उक्सवुक्से सोमः सोम उक्सवुक्स उक्सवुक्से सोम इन्द्रमिन्द्रगं सोम उक्सवुक्स उक्सवुक्से सोम इन्द्रम् उच्छ उच्छ इत्युक्ते उक्थे सोम इन्द्रमिन्द्रगं सोमः सोम इन्द्रं ममाद ममादेन्द्रगं सोमः सोम इन्द्रं ममाद ममादेन्द्रमिन्द्रं ममाद नीचे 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 ममादेन्द्रमिन्द्रं ममाद नीचे नीचे ममाद नीचे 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 ममाद ममाद नीचे नीचे मघवानं मघवानं नीचे नीचे ममाद ममाद नीचे नीचे मघवानं नीचे नीचे मघवानं मघवानं नीचे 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 मघवानगं सुतासः सुतासो मघवानं नीचे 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 मघवानगं सुतासः नीचे नीचे गति नीचे नीचे मघवानगं सुतासः सुतासो मघवानं मघवानगं सुतासः मघवानमिति मघवानं सुतासगिति सुतासः यद्यदीकं सबाधः सबाध यद्यदीकं सबाधः सबाधः सबाध ईमीगुं सबाधः पितरं पितरगुं सबाधगीमीगुं सबाधः पितरम् सबाधः पितरं पितरगं सबाधः सबाधः पितरन्नन पितरगं सबाधः सबाधः पितरन्न सबाधगिति सबाधः पितरन्नन पितरं पितरन्न पुत्राः पुत्रान पितरं पितरन्न पुत्राः पुत्राः पुत्रानन पुत्राः समानदक्षाः समानदक्षाः पुत्रानन पुत्राः समानदक्षाः पुत्राः समानदक्षाः समानदक्षाः पुत्राः पुत्राः समानदक्षा अवसे वसे समानदक्षाः पुत्राः पुत्राः समानदक्षा अवसे समानदक्षा अवसे वसे समानदक्षाः समानदक्षा अवसे हवन्ते हवन्ते वसे समानदक्षाः
समानरक्षाः समानरक्षा अवसे हवन्ते समानरक्षारिति समानरक्षाः अवसे हवन्ते हवन्ते वसे वसे हवन्ते हवन्त इति हवन्ते रसेनाग्ने रसेन तेजसा तेजसा रसेनाग्ने रसेन तेजसा रसेन तेजसा तेजसा रसेन तेजसा जातवेदो जातवेदस्तेजसा रसेन तेजसा जातवेदः तेजसा जातवेदो जातवेदस्तेजसा तेजसा जातवेदो विजातवेदो तेजसा जातवेदो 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 विरोचसे रोचसे विजातवेदो जातवेदो विरोचसे जातवेदगिति जातवेदः विरोचसे रोचसे विरोचसे रोचसगिति रोचसे रक्षोहामि वचातनो रक्षोहामि वचातनः रक्षोहेति रक्षः अमी वचातन इत्यमीव चातनः अन्वन्वपोपो अन्वचारिषमचारिषमन्वपोपो अन्वचारिषम् अन्वचारिषमचारिषमन्वचारिषकुं रसेनाचारिषमन्वचारिषकुं रसेन रसेनाचारिषमचारिषकुं रसेन सकुं रसेनाचारिषमचारिषकुं रसेन सकुं रसेन समसृक्ष्मह्य सकुं रसेन समसृक्ष्महि समसृक्ष्मह्य सकुं समसृक्ष्महि सृक्ष्महेत्य सृक्ष्महि यस्वागुम् अग्ने